ॐ तेन सोऽस्याभीष्टः प्रीतः यद्गारः पत्य आज्यमधिश्रयन्ति सम्पत्नीर्याजयन्ति तेन सोऽस्याभीष्टः प्रीतः यदाहवनीये जुह्वति तेन सोऽस्याभीष्टः प्रीतः यत्सभायां विजयन्ते तेन सोऽस्याभीष्टः प्रीतः यदा वसथेन्न गुंहरन्ति तेन सोऽस्याभीष्टः प्रीतः तथा सर्वे प्रीता अभीष्टा आधीयन्ते प्रवसाथ मेष्यन्नेव मुपतिष्ठे तैकमेकं यथा ब्राह्मणाय गृहे वासने परिदाय गृहानेति तादृगेव ततो पुनरागत्योपतिष्ठते सा भाग्येयमेवैषां ततो सा तत ऊर्ध्वारोहतु सारोहिण्यभवतु तद्रोहिण्यैरोहिणीत्वं रोहिण्यामग्निमादधीता स्वयेवैनं योनो प्रतिष्ठितमाधत्ते वृध्नोत्यनेन। ॐ